सर्वेभ्यो नमो नमः। न दैवांशो ददात्यन्नं न रुद्रो रुद्रमर्चयेत् नानृषिः कुरुते काव्यं न विष्णुः पृथिवीपतिः। अर्थात् यस्मिन् दैवांशः नास्ति सः अन्नं दानं कर्तुं न शक्नोति। तथैव अरुद्रो भूत्वा रुद्रम् अर्चयितुं न शक्नोति। तथा नानृषिः कुरुते काव्यं, ऋषिः अभूत्वा काव्यं कर्तुं न शक्नोति। तथैव विष्णु अंशम् अस्वीकृत्य अभूत्वा पृथिव्याः पालनं कर्तुं राजा भवितुं नार्हति। अतः अन्नं ददाति इत्युक्ते दैवांशसम्भूतः एव सः अस्ति। काव्यं करोति इत्युक्ते सः ऋषिः एव अस्ति। रुद्रमर्चयति इत्युक्ते सः रुद्रः एव अस्ति। राज्यं पालयति इत्युक्ते सः विष्णुः अस्ति इति मन्तव्यम्। अस्तु।